ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्री ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मी अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मी अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मी अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मी अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मी अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मी अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मी अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मी अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मी अस्माकं दारिद्र्यनाशय धनं देहि देहि
श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मी अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवन महालक्ष्मै अस्माकं दारिद्र्यनाशय धनं देहि देहि क्लीं ह्रीं श्रीं